हरिः ॐ बृहस्पते अतियदर्जो अरेहाद्युमद्विभादिक्रतुमज्जनेघो यद्येदयच्छवस हृतपरजात तदसमाशूद्रविना धेहि चित्रम् आदौ ब्रह्मा मध्ये विष्णुरन्ते देव सदाशिवः मूर्तित्रयस्वरूपाय दत्तात्रेय नमोऽस्तु ते। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरा गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। सद्गुरु साईनाथ चरणारविन्दाभ्यां नमः। सायं पूजनार्थे चन्दनं त्वां गन्धर्वा अघनौस्त्वामिन्द्रस्त्वां बृहस्पतिः त्वामोघधे सोमो राजा विद्वान्यक्ष्मादमुच्यत।